श्रीमते रामानुजाय नमः। श्रीमते निगमान्त महादेशिकाय नमः। श्री हयवदन पंचाशत् आचार्यान् बहुशः प्रणम्य निगमान्तार्या महादेशिकान् मान्यं श्रीयति सार्वभौमम् अनिशं भक्त्या शटारिं क्रमात् गोदां रङ्गपतेः गुणैरभिगतः श्रीमत्तुरङ्गाननं कृष्णं श्रीनवनीतनर्तनपरं वन्दे परं दैवतं। नाहं योगिषु कर्मटेषु विबुधेष्वात्मावलोकिष्वहो नाहं भक्तगणेषु वाग्विलसितेष्वाराधकैकान्तिषु नाहं शिष्यसुघोषणैकमुदितेष्वाचार्यवर्गेषु वा कस्मान्माम् अवृणोर्हयानन विभो त्वत्पूजनार्थं वद। नाहं त्वच्चरणारविन्दमहिमां जानामि वाचान्निधे नाहं कोमलफुल्लपूर्णहृदयं जानामि ते शोभनं नाहं चिन्तितुमप्यभीप्सितमितः शक्नोमि नानामतिः एषा रावकृपाद्रदुष्टिकलनात् नातो ममासि प्रभो। नाहं कामजयी भवामि न शिवो मे कामना भूयसी वाप्या रामविहार गेहलतिकारत्र स्थलीमण्डपान् कृत्वा त्वां ललनासहस्रसुभगं लीलारसालङ्कृतं साध्वाराधयितुं हयानन चिरात् मन्मानसं वाञ्छति तत्तद्वक्षितपूरणे प्रियतमां वाचं वदन्यादरात् भूरि द्रव्यसमर्पणे तु बहुधा चाराधयन्त्यन्वहं पत्री भातृसुताश्नुषा बुधवरा सम्बन्धिनः संस्मृतौ देवत्वं तुलसीदलेन मुदितो मां केवलं पालय। साधुभ्यः चरणारविन्दयुगलैकान्तिभ्य एव प्रभो पूर्णं वित्तमदा व्यधाश्च महितान् वित्तेश्वरांस्तान् मुदा चिन्तातीतमहत्वमस्तु भवतः श्रुत्या प्रतीतं परं त्वत्पादे करतेः भूरि करुणाम् आदास्त्व मय्यादरात् शास्त्राणां निचयः सुमेरुसदृशः शान्ते प्रजानां कृतः सङ्गः कल्पनि काभिमानगतया प्राज्ञाज्ञ संवेदतः वक्तृश्रोतृगणेषु कर्मविदुरेष्वाचारशून्येष्वहो शान्तिः केवलकथारावो हि जीयते तुष्णिर्मे परमा कलावघनिधौ व्यामोहसाम्राज्यतः भ्रान्तेषु प्राणयालयेषु बहुधा धावत्सु विद्वत्सु च कृत्यं वेद्मि न वेद्मि साधुचरितं यत्पादमूलं श्रितः श्रीमन्मन्दिरे लेपनादिकरणे तुष्टो हयास्यां भजे श्रीमान्नाभिभवः सदा श्रुतिगणैः श्रीभारतीवल्लभः व्याससूत्रपुराणभारतमुखै नारायणांशो मुनिः वेदान्तद्वयसामरस्य कृतिभिः श्रीवेङ्कटेशो गुरुः त्वामाराध्य हयास्य तुष्टिम् अभजन् क्वाहं कथं वा स्तुवे ज्ञानानन्दमयं श्रिया विलसितं शान्तोदितं मे प्रभुं दिव्यानन्तगुणोज्ज्वलं दिविशदां श्रेयप्रदं शाश्वतम् अज्ञो दुःखमयः श्रिया विरहितः शान्त्यादिदूरः कलः स्तोतुं वाञ्छति चापलात् मम मनस्त्वां मां क्षमस्वादरात् विश्वासो विपुलस्तथापि विदुषां वृत्त्या मनो मुह्यति विश्वापृतवित्तविभग्रमगतौ वेदागमापाश्रये चित्तं वित्तगतं गतं च चरितं धर्मो विलीनः प्रभो मां दौशकनिधिं हयास्य कृपया पारं नय त्वत्पदम् प्रायस्त्विमुखाः नयन्ति दिवसान् सौख्यादिभाजो भुवि त्वत्पादैकरतः श्रमेण सहित तान् चायते भिक्षुवत् पूर्वोपार्जितपुण्यभोग इति वा तज्जन्म वेलेति वा नष्टं तद्वयमित्यहो तव पदे हित्वा क्व यामि प्रभो केचिन्मा परितो हसन्ति सरणिं जानाति नो जीवितुं किं देवः स्वयमेव यच्छति मुखे स्वाद्यं च खाद्यं सदा भूयस्ते परितो हसन्तु विबुधा जानान्तु मामल्पकं देव त्वच्चरणारविन्दमधुपो जीवामि वागीश्वर
मन्नाते त्वयि रक्षणैकनिरते लक्ष्मी विशिष्टे सदा व्यामोहने बहिश्चरो व्यतनवं भूर्येव वित्तत्वयम् एवा प्रीतिपुरस्सरं धनमधुः म्लानान नास्तेऽधुना नित्यं स्मरे मुखप्रमोचय ऋणात् वागीश पाहि प्रभो कालो मोहसहोदरः ग्रसति मे शक्तिं मतिं शोभनां भक्तिग्नि विपरीतसंशयपरा बुद्धिर्मदीयस्थिरा कानि स्वेच्छविहारशक्तिरहितान्यात्मापहारीण्यहो देवत्वं करुणी निरीक्षणबलात् वागीश पाहि द्रुतं ख्यातिं नैव ददासि साधु समितौ विद्वद्गणे हर्ष्यति भूतिं भव प्रचारकरणे रात्रिं दिवं जागृति शक्तिं दिक्षु सुघोषणाय यशसो वेदान्तसूरे सदा किं वा ते मयि कोपमूलमव मां श्रीवाजिवक्त्रप्रभो धन्योऽहं हरिसेवया नियतया संवित्ति संभिन्नया काम्या भोगविदूरया मधुरया सञ्जीवनीरूपया आलोकेन समर्पणेन वचसां विज्ञापनेनादरात् पानेनातुलगन्धकृष्णतुलसी धृत्या शुभां शंसनात् लीयन्तं बहुपातकानि तरसा त्वन्नामि संकीर्तिते जायन्ते कलिदोषवेगवशतो भूयोऽपि नश्यन्ति च उत्पत्तिस्थितिनाशतो बहुतरं पापावृतो मादृशो हे वागीश विदत्स्व पापनिचयं निर्लिप्तमस्मिन् जने शुष्कं व्यर्थ उदीरयामि वचनं सर्वत्र मोहादिना प्रायस्तत्कलहप्रदं च विफलं कालं न्यायाद्भुतं मात्सर्येण बुधामितं पच जनासाराण विज्ञा सदा कष्टं मोचय वागदेशकृपया वाचाटता दोषतः मामत्युद्भुत बाजिकन्दर विभो दीनं दृशा स्वच्छया कल्याणाकर कल्पकामरतरो तूर्णं मुदा लोकय देव्या लिङ्गन नित्यतृप्ति विकसत् पद्मे क्षणत्वं क्षणात् दुग्धोषं तिमिरं विदूरय कृपा वेगेन सन्दुच्चितः मग्रं संस्मृति कर्दमे जगमिव ग्राहेण कृष्टं दृढं लग्रं भीषणकाममोहनिविडे जाते द्विजं दुर्गतम् आशापाशपिशाचभूतनिवहाविष्टं यथा बालकं दुर्वारश्रमदुःखितं हयमुख त्रायस्व मां सेवकं कर्माण्यद्भुतशक्तिमन्ति बहुधा कर्षन्ति घर्षन्ति च प्रायप्राज्ञगणोऽपि हातुमवशो दुःखाकरोण्यन्ततः वैदुष्यं गणसञ्चयः कुलमहत्ता धीरतावश्यता नालं कर्म विमोचनाय चरणौ वागीशते संश्रये नैश्चित्यं निरपाय सेवनतनं निर्वाह आशागणाः नैपुण्यं निरयादिदूरवसितः नेतृत्वमास्ताधृतिः निर्नीतः निखिलार्थनीतिनिरतिः नानाता नामयो नूनं सैन्धवकन्दरस्य महसः सेवाफलं निश्चितम् त्वत्पादाश्रयणं वदन्ति विबुधा संसारसन्तारकं सारं सारतरं सदा सुमनसां सारोत्तमं साधनं साध्यं साध्यगणैः समाधिनियतैर्शिष्टैरताङ्गीकृतं योगक्षेमबहो हयास्य चरणौ विन्दाभिते सन्ततं त्वत्कार्यं मधुसूदनं तव तनुर्माध्वी तथा भारती प्राज्ञास्त्वां मधुसूदनं श्रुतिवशा दामेर्द्र यन्त्यादरात् मान्यं मानसमन्वहं मधुमयं मावासवक्षपदं वृत्तिं कल्पय साधु मे मधुमयीं वागीशमध्वाशय पीतं वानरपुङ्गवैर्मधुवनं विध्वंसितं तावकैः धृत्वा दानवपुङ्गवो मधुरपि त्वल्लीलया नाशितः मध्वानन्दसुखानुभूतिविमुखा प्राज्ञा मधुं भुञ्जते त्वं त्वेहे मधुमत्तया कलयितुं वागीश मे जिह्नया अश्वमेध्यमृगो जवस्य विदितः सेनाग्रगण्यः सदा हेषा पञ्चजनोद्भवस्य सदृशो यस्य ध्वनिर्वीरः धीरो धीरनिषेवितः तव शिरो स्वस्याभवत् भाग्यतः त्वं वेगेन सुहेशया सपदि मां संरक्ष वागीश्वर
बुद्धिस्ते दयिता स्मृतिसहचरी ख्याता श्रुतिसोदरी दिव्या सा प्रतिभासुता प्रियसखी मेधा धृतिस्ते सृषा भूतिः सा परमानुभूतिनिचयः सद्वासना बान्धवाः आभिसंयुत वागधीश भगवन् मां संश्रुते स्तारय मंत्रं साधु जपे सदैव मनुजो भक्त्या नियत्या भुवि श्रद्धावान् स्ववर्ण दोषरहित हित्वान्यपर्यम्बिया सिद्धिं विन्दति धीर एव भवति श्रीमान् स विद्यात् ते दुर्गं मन्त्रमहं विहाय चरणौ ते संश्रये वाग्विभो सर्वाभीष्टफलप्रदाननिरतः श्रीमान् दयावारिधिः योगक्षेम बह सदा पदयुगे युक्तात्मनाम् अर्चतां साधूनाम् अभिरक्षणाय बहुधा दिव्यावतारान् वहन् देवो वाजिमुखः स्थितं पदयुगे जागर्तु मां रक्षतु दिव्यापाङ्गविशेषतस्त्रिभुवनं ते निवृत्तं सर्वतः दिव्यं चक्षुरितीरितः सुमनसां त्वं दृश्यसे शाश्वतं चक्षुस्ते प्रददामि दिव्यमधुना पश्यत्वमित्युक्तवान् हे चक्षुप्रदः दुष्टिमद्य कृपया देहि स्थिरां मे प्रभो वेदान्ताद्वसु शुद्धभक्तशरणौ ज्ञानक्रियामार्गयो दुष्टिर्न प्रसरत्यहो कथमपि स्वल्पापि मन्दस्य मे वाडम्मासु सुदीक्षण दुष्टिरधुना स्थूलापि लोकायता मन्दीभावम् उपैति हन्त भगवान् दृष्टिं स्थिरां देहि मे ज्ञानं सर्वसुखप्रसारसुभगं यास्यास्ति स भ्राजते तज्ज्ञानं यदि लोकमात्रनिरतं ख्यात्यादितं केवलं विज्ञानेन पदं प्रयान्ति यत यस्ते शुद्धसत्त्वाः स्थिरं ज्ञानानन्दमयं हयास्यमधुनां देवं प्रपद्ये ततः विज्ञानम् अतिविभ्रमाय जनताक्षोभाय सम्पद्यते लोके पण्डितपामर स्मयकरं वेदान्तधिकारकं येनास्मिन् समये मितं पचतया मुह्यन्ति सर्वे जनाः जल्पन्त्यज्ञजने हयास्य कृपया नैवास्मि ते वञ्चितः वर्णस्ते विविधो युगानुगुणतो विद्वद्भिरांशंसितिः केचित्वा प्रणयप्रकृष्टमनसा पृच्छन्ति वर्णं मुदा इच्छातस्त्वमनन्तवर्णम् इति चेत् भक्तप्रहष्टो भवेत् त्वं शुद्धस्फटिकाम् एव भगवन् विभ्राजसे सर्वदा वेदात्मा विनतासुतः स्वयमदात् त्वन्मन्त्रवर्णक्रमं तेन त्वं श्रुतिशेखरार्य गुरुणा भक्त्या मुदा स्तूयत मन्त्रं वा विनतार्पकं गुरुवरं जानामि नो देशिकं तस्य श्रीचरणारविन्दयुगलं ध्यायामि संरक्ष मां हे वागीश भवत्प्रभावमखिलं विद्याधरा जानते नान्ये किं पुरुषास्तथैव मनुजाः किं वानराः पन्नगाः नूनं कापतगा भवन्ति कुजना ये भक्तिहीनस्त्वयि क्षेमायाहम् अनन्तदैववशतः त्वां भावये हर्निशं बुद्धिर्मे न हि धावति स्थिरतरा कुत्रापि दैवान्तरे येनाहं श्रुतिशेखरार्यचरणां भोजेन कृष्टः सदा तेन त्वत्पदपङ्कजीयमधुना पीतेन कामं सुखी तिक्ताम्लादिरसो हयास्य रुचये कल्पेतवस्कस्मावपि वित्तानां व्ययतः श्रमेण बहुना साध्येष्वमेधाधिके यावज्जीवम् अतन्त्रितेन विधिना कार्ये गृहोत्रादिके सर्वेषु परतेषु कर्मनिचयात् भ्रष्टेषु भीत्याद्विजे अश्वास्यो चरणो भजामि शरणं विश्वस्य चाश्वस्य ते व्यर्थालापकथा शताब्दी निहता जिह्ना तथा मे श्रुति लग्रे गाढम् अपार्य दुर्वचवचो गुम्फश्रुतौ सन्ततं पादौ स्वेच्छगति करो च भवतः सेवातिरिक्तादरौ कल्याणं कथम् अप्नुयां करुणया वीक्षस्व वागीश्वर आशा मे महती धनार्जनविधौ सख्यातिसम्पादने सौदारामसुदीर्घिकादिरचने विद्वज्जनानन्दने ग्रन्थानाम् अनुशीलने च रचने नास्ति प्रवृत्तिस्वतः त्वत्पादद्वयसेवयैव दिवसान् युक्तान् निनेषाम्यदम् वेदोऽनन्त इतीर्यते स्मृतिरपि
बहुत्वात्वता शिष्टाचारविदापि कालगुणतो देशा च नानाविधा तिष्वेतेष्वभिमानमूलगतिषु स्वच्छन्दनीतेषु चेत् पन्तानं कुमुपाश्रयेव भवतः सेमां विना शाश्वतीम् आनन्यं गुणकर्मजन्मगतिषु श्रेष्ठाभिधानेष्वपि ज्ञातं नाम वहन्ननान्त इति च त्वं भ्राजसे सर्वदा नान्तोऽस्तीति पुरा त्वयैव विवृतं शेषोऽप्यनन्तो भवत् पापान्नन्त्यवहे हयास्य करुणानान्त्यं विदस्त्वादरात् सत्यं ज्ञानम् अनन्तमद्भुतसुखं ब्रह्मामलं शाश्वतं यो वेदात्मनि सुस्थितं हयमुखं देवं विपश्चित्तमः सर्वान्तेन सहैव कामनिवहान् आप्नोति दिव्यानिति ज्ञात्वानन्तसुखाय साधुकलये मन्मानसेनाधुना स्वच्छन्देऽपि परावरत्वविभवे सर्वज्ञतायामपि सृष्टत्वेऽपि समस्तसूरिनिवहेत्यत्वेऽपि साम्येऽपि वा सर्वत्र प्रतिरुद्रशासनतरेतरते यत्यादरात् पुस्तकं ऋत्वा वेदयसि प्रमाणशरणे भार्यं हयास्येति किं न्यायं तत्कृतुमामनन्ति विबुधा यो यत्क्रतुर्मानवः स प्रेत्यापि तथैव मुक्तिविषये यद्वा यथा वा भवेत् श्रीमन्वेदशिरो गुरु तव करो साक्षात् करोति स्म यः स्वीयं हस्तयुगं तथैव धृतवान् अत्रैव नो रक्षितुं नाहं शास्त्रगणानमवैमि हृदयं तेषां च सारक्रमं यद्दा पण्डितमण्डलीयविविधाचारान् विवेक्तुं क्षमः अद्वामानसभावरक्षणविदौ सम्भावना नास्ति मे चेष्टां कामपि वापलेन तनवै तुष्टे हयास्य प्रभो गायत्रया बहुलक्षवारकृतया मन्त्रान्तराणां जपात् प्राणायामशतेन दिव्यवचसाम् आम्रेडनेनानिशं श्रीमद्भागवतादिसूनृतगिराम् आवृत्तिभिस्फूक्तिभिः त्वामाराधयितुं प्रभुर्न चरणारश्वास्य ते संश्रये हंसारूढविधातृबोधनपरव्याख्यानमुद्राकरः वेदान्तद्वयपारदुःपरमहंसाद्येड्य पादाम्बुजः श्रीमन्मानस राजहंसविपुलश्रीरस्तु मन्मानसे वागीशस्तुरगाननः स्फटिकभूभुत् सत्त्ववर्णः सदा कल्याणं तुरगाननः कलयतात् आनन्दवल्लीयुतः योगक्षेमवः समस्तजगतां योगाय मे कल्पतां विरागतादि सुगुणास्तोमं विदत्तां सदा सेवां सम्पदमद्भुतां दिशतु मे दैवीं मुदा शाश्वतीम् इत्थं श्रीनिधिराघवोत्रिकुलजो वागीशसेवारतः तद्दत्तेन दृशा निरन्तरतया संसेवमानो मुदा दृष्टिं प्राप्य पुनः प्रकाशितमतिः पादारविन्दे स्तुतिं दिव्यामर्पयति प्रियेण पठतां सम्पद्यतां मङ्गलम् इति श्री हयवदन 50 समाप्ता।